लक्ष्मी नमः नाम्नां साष्टसहस्रं च ब्रूहि गार्ग्य महामते महालक्ष्म्या महादेव्या भुक्ति मुक्त्यर्थ सिद्धये गार्ग्य उवाच सनत्कुमारवासीनं द्वात सादित्य सन्निभम् त्यागिनामर्थ सिद्धये सर्वलौकिक कर्मभ्यो विमुक्तानाम् हिताय वै भुक्तिमुक्तिप्रदम् जप्यम् अनुब्रूहि दयानिधे सनत्कुमार भगवन् सर्वज्ञोऽसि विशेषतः आस्तिक्य सिद्धये नूना साधनम् न्ति मानवः सर्वे धनाभावेन केवलम् सिद्ध्यन्ति धनिनो न नैव धर्मार्थकामनाः दारिद्र्यध्वंसिनीनाम केन विद्या प्रकीर्तिता केन वा ब्रह्मविद्यापि केन मृत्यु विनाशिनी सर्वासांसारभूतैका विद्यानाम् केन कीर्तिता प्रत्यक्षसिद्धिदा, सिद्धिदा ब्रह्मण् तामाचक्षुदयानिधे साधु पृष्टम् महाभागा सर्वलोकहितैषिणः महातामेश धर्मश्च ज्ञानेषामिति मे मतिः ब्रह्म विष्णु महादेव माहेन्द्रादिमहात्मभिः सम्प्रोक्तम् कथयाम्याद्यलक्ष्मी नाम सहस्रकम् यस्योच्चारणमात्रेण दारिद्र्योन्मुच्यते नरः किम् पुनस्तज्जपाजापि सर्वेष्ठार्थानवाप्नुयात् अस्य श्रीलक्ष्मी दिव्यसहस्रनामस्तोत्रमहामन्त्रस्य आनन्दकर्दमचित् कीतेन्दिरासुतादयो महात्मानो महर्ष्यः अनुष्ठुच्छन्दः विष्णुमार्या शक्तिः महालक्ष्मी परा देवता महालक्ष्मी प्रसाद द्वारा सर्वेष्ठार्थ सिद्ध्यर्थे जपे विनियोगः ध्यानम् पद्मना पद्माक्षीं देवीम् पद्मवासिनीम् पद्मवक्त्राम् पद्महस्ताम् वन्दे पद्मा, पद्मा, पद्मा महर्निषम् पूर्णे दूवदनां दिव्यरत्नाभरणभूषिताम् वरदाभयहस्ताढ्याम् ध्याये चन्द्र इच्छारूपां भगवतः सच्चिदानन्दरूपिणीम् सर्वज्ञां सर्वजननीं विष्णुवक्षस्थलालयाम् दयानुमानि सन्ध्यायेत् सुखसिद्धि स्वरूपिणी नित्यागतानन्त नित्यानन्दिनी जनरञ्जिनी नित्यप्रकाशिनी चैव स्वप्रकाशा स्वरूपिणी महालक्ष्मीर् महाकाली महाकन्या सरस्वती भोगवैभव सन्धात्री स्या महामाया महादेवी महेश्वरी रिलेखावरमा शक्तिर्मात्र कावीज रूपिणी नित्यानन्दा नित्यबोधानादिनी जनमोदिनी सत्य प्रत्ययनी चैव स्वप्रकाशात्मरूपिणी त्रिपुरा भैरवी विद्या हंसा वागीश्वरी शिवा वा च महा काली कराली च महाकाली तिलोत्तमा काली कराल वक्त्रान्ता कामाक्षी कामदा शुभा चण्डिका चण्ड रूपेशा चामुण्डा चक्रधारिणी त्रैलोक्य जयिनी देवी त्रैलोक्य विजयोत्तमा सिद्धलक्ष्मी क्रियालक्ष्मी मोक्षलक्ष्मी मोक्ष प्रसादिनी उमा भगवती दुर्गा चान्द्री दाक्षायणी शिवा प्रत्यङ्गिरा धरा वेला लोकमाता हरिप्रिया पार्वती परमादेवी विद्या प्रदायिनी अरूपा बहुरूपा च विरूपा विश्वरूपिणी पञ्चभूतात्मिका वाणी पञ्चभूतात्मिका परा कालि मा पञ्चिकावाग्नि हवि प्रत्यधिदेवता देवमाता सुरेशाना देव गर्भाम्बिका जितिः संज्ञा जाति क्रिया शक्ति प्रकृत्य मोहिनी मही यज्ञविद्या महाविद्या गुह्य विद्या ज्योतिष्मती महामाता सर्वमन्त्रफलप्रदा दारिद्र्यध्वंसिनी देवी हृदय ग्रन्थिभेदिनी सहस्रादित्यसंकाशाचन्नि